ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्तुष्टुवागुंसस्तनोभिः विषेम देवहितमिराजुः सुस्त्रीन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं शान्तिः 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 ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं हर्तं वच्मि सत्यं वच्मि अव त्वं माम् अवक्तारम् अवश्रोतारम् अवतातु सर्वतो मां पाहि पाहि समन्ता त्वं वाङ्मयस्तं च मह्यतमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दातिर्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयिलेमेष्यति सर्वं जगदिदं त्वयि प्रतीति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरापवङ्गणादेयं पूर्वमुच्छार्यावर्णादीन् तदनन्तरमनुस्वारपरतरः अर्धेन्दुलुसितं धारेण ऋत्वं एतत्तपवनस्वरूपङ्गकारपूर्वरूपमकारो मध्यमरूपमनुस्वारस्याञ्जरूपमिन्दरुत्तररूपन्नादसन्धानं संहिता सन्धिः सैषा गणेशी विद्याकाणकर्षिः दुर्गायत्री छन्दः श्रीमहागणपतिर्देवताभोऽङ्गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चित्रहस्तं वासमङ्कुशधारिणं अर्धं च वरदो हस्ते बिभ्राणमूषिकध्वजं रक्तं लम्बोदरं सप्तकर्णौ रक्तवाससं रक्तगन्धानुलिप्तन्ताय विघ्नविनाशने सविसदाय श्रीवरदमूर्तये नमो नमः भद्रं ददातु ओं शान्तिः शान्तिः शान्तिः। ओं नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशने सविसदाय श्रीवरदमूर्तये नमो नमः भद्रं ददातु ओं शान्तिः शान्तिः शान्तिः। ओं याफलनिर्याफला पुष्पायास्य पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्त्वगुंहसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्माच्छुभं मे स्यात् अतः शान्तिं प्रयच्छ मे फलदानकल्पोक्तसम्पूर्णसकलपुण्यफलावाप्तिरस्तु। ओं नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओं नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमो गणाभ्यः श्रीमहतीभ्यश्च वो नमो नमो ग्रसेभ्यो ग्रस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः। आपोहिष्टामयो भवस्थानमूर्जे दधातनामहे रणाय चक्षसे यो वस्य वदमोरसस्य भाजे देहनः शरीरमातरः स्मारङ्गमामवो शिक्षया यजन्वध आपो जनयथा जनः शुद्धोर्गस्नानं समर्पयामि फलोर्गस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। ओम हिरण्यपात्रं मधो पूर्णं ददाति मदव्यो दानेति एकधा ब्रह्मणोपहरति एकधैव यजमानः आनस्तेजो ददातं राजं जगराजं जातस्त्रीयाजनोहे लक्ष्मीराष्ट्रस्यामुखेतया मासगं सृजामसि सन्तः श्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। आनन्दकर्पूर दिव्यनीराजनन्दरशयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि। हर नमः पार्वतीसुतये हर हर महादेव हर तेजो नीराजनं चक्षुः शिरसि धारया नीराजनन्दरशयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि। वरसिद्धिविनायक चतुर्थी महाप्रभुपुण्यकाले श्री वल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी देवता सहिता श्री वरसिद्धिविनायक स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु। प्रसादेन मनोभीष्ट सिद्धिरस्तु। समस्त कार्यक्रम संकल्पित कार्यक्रम दिग्विजय अभिवृद्धि सिद्धिरस्तु। वरसिद्धिविनायक स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु।